श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं चतुर्थः सर्गः। हनुमान् श्रीरामं प्रति पम्पागमन आगमनकारणं पप्रच्छ। रामनोदितो लक्ष्मणः सीतावियोगान्तं रामेति वृत्तं विनिवेद्य कबन्धप्रेरणात् सुग्रीवसङ्ख्यसम्पादनम् अत्र आगमने हेतुरित्युवाच। सुग्रीवस्यापि रामसमानदुःखतां निरूपयन् हनुमान् रामप्रसादापेक्षां दर्शयन् प्रकटितस्वस्वरूप स्वरूपस्थौ स्कन्दे निवेश्य ऋष्यमूकं प्राप। ततः प्रहृष्टो हनुमान् कृत्यवानिति तद्वचः श्रुत्वा मधुरभावं च सुग्रीवं मनसागतः। भाव्यो राज्यागमस्तस्य सुग्रीवस्य महात्मनः यदयं कृत्यवान् प्राप्तः कृत्यं चैतदुपागतं। ततः परमसंहृष्टो हनुमान् प्लवगौतमः प्रत्युवाच ततो वाक्यं रामं वाक्यविशारदं किमर्थं च वनं घोरं पम्पाकाननमण्डितम् आगतः सानुजो दुर्गं नानाव्यालमृगायुतम्। तस्य तद्वचनं श्रुत्वा लक्ष्मणो रामचोदितः आचचक्षे महात्मानं रामं दशरथात्मजं। राजा दशरथो नाम द्युतिमान् धर्मवत्सलः चातुरन्यं स्वधर्मेण नित्यमेवाभिपालयन् न द्वेष्टा विद्यते तस्य स तु द्वेष्टि न कञ्चन। स तु सर्वेषु भूतेषु पितामह इवापरः अग्निष्टो माधिभिर्यज्ञैरिष्टवानाप्त दक्षिणैः तस्यायं पूर्वजः पुत्रो रामो नाम जनैश्रुतः। शरण्य सर्वभूतानां पितुर्निर्देश पारगः ज्येष्ठो दशरथस्यायं पुत्राणां गुणवत्तरः। राजलक्षणसंयुक्तः संयुक्तो राज्यसम्पदा राज्यात् भ्रष्टो मया वस्तुं वने सार्धमिहागतः। भार्यया च महाभाग सीतयानुगतो वशी दिनक्षये महातेजः प्रभयेव दिवाकरः। अहमस्यावरो भ्राता गुणैर्दास्यमुपागतः कृतज्ञस्य बहुज्ञस्य लक्ष्मणो नाम नामतः। सुकार्हस्य महार्हस्य सर्वभूतहितात्मनः ऐश्वर्येण विहीनस्य वनवासे रतस्य च। रक्षसा अपहृता भार्या रहिते कामरूपिणा तच्च न ज्ञायते रक्षः पत्नी येनास्य वा हृता। धनुर्नाम दितेः पुत्रः शापाद्राक्षसतां गतः आख्यातस्तेन सुग्रीवः समर्थो वानराधिपः। न ज्ञास्यति महावीर्यस्तव भार्यापहारिणम् एवमुक्त्वा धनुःस्वर्गं व्राजमानो दिवङ्गतः। एतत्ते सर्वमाख्यातं याथा तत्येन पृच्छतः। अहं चैव च रामश्च सुग्रीवं शरणं गतौ एष दत्त्वा च वित्तानि प्राप्य चानुत्तमं यशः। लोकनाथः पुरा भूत्वा सुग्रीवं नाथमिच्छति। सीता यस्य स्नुषा सा चासीत् शरण्यो धर्मवत्सलः तस्य पुत्र शरण्यस्य सुग्रीवं शरणं गतः। सर्वलोकस्य धर्मात्मा शरण्या शरणं पुरा गुरुर्मे राघवः सोऽयं सुग्रीवं शरणं गतः। यस्य प्रसादे सततं प्रसीदेद्युरिमा युरिमा प्रजाः स रामो वानरेन्द्रस्य प्रसादमभिकाङ्क्षते। येन सर्वगुणोपेताः पृथिव्यां सर्वपार्थिवाः
मानिता सततं राज्ञा सदा दशरथेन वै तस्यायं पूर्वजः पुत्रस्त्रिषु लोकेषु विश्रुतः सुग्रीवं वानरेन्द्रं तु रामः शरणमागतः शोकापि भूते रामे तु शोकार्ते शरणं गते कर्तुमर्हति सुग्रीवः प्रसादं सह यूतपैः एवं ब्रुवाणं सौमित्रिं करुणं साश्रुपातनं हनुमान् प्रत्युवाचेतं वाक्यं वाक्यविशारदः ईदृशा बुद्धिसम्पन्ना जितक्रोधा जितेन्द्रियाः द्रष्टव्या वानरेन्द्रेण दिष्टया दर्शनमागताः स हि राज्याच्च विभ्रष्टः कृतवैरश्च वालिना कृतदारो वने त्रस्तो भ्रात्रा विनिकृतो भृशं करिष्यति स साहाय्यं युवयोर्भास्करात्मजः सुग्रीव सह चास्याभिः सीतायाः परिमार्गणे इत्येवमुक्त्वा हनुमान् श्लक्ष्णम् मधुरया गिरा बभाषे साधु गच्छामः सुग्रीवामिति राघवम् एवं ब्रुवन्तं धर्मात्मा हनुमन्तं च स लक्ष्मणः प्रतिपूज्य यथा न्यायम् इदं प्रोवाच राघवम् कपिः कथ्यते हृष्टो यथायं मारुतात्मजः कृत्यवान् सोऽषि सम्प्राप्तः कृतकृत्योऽसि राघव प्रसन्नमुख वर्णश्च व्यक्तं दृष्टश्च भाषते नानृतं वक्ष्यते वीरो हनुमान् मारुतात्मजः ततः स सुमहाप्राज्ञो हनुमान् मारुतात्मजः जगामादाय तौ वीरौ हरिराजाय राघवौ भिक्षरूपं परित्यज्य वानरं रूपमास्थितः पृष्ठमारोप्य तौ वीरौ जगामकपिकुञ्जरः स तु विपुलयशा कपिप्रवीरः पवनस्तुतकृतकृत्यवत्प्रहृष्टः गिरिवरमुरुविक्रमः प्रपात प्रयातः स शुभमतिः सह रामलक्ष्मणाभ्याम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे चतुर्थः सर्गः।